तरङ्गिण्याः बुद्धिमत्ता। यदा श्यामः 20 वर्षीयः जातः तदा कदाचित् पितामही तं स्वसमीपम् आहूय, वत्स, इदानीं यद्यपि भवान् प्रौढः अस्ति तथापि नितरां मुग्धः, लोकव्यवहारे अनिपुणः च। विलक्षणे एतस्मिन् प्रपञ्चे जीवितुं यत् कौशलम् आवश्यकं तत् सर्वथा नास्ति भवतः। एतस्मिन् ग्रामे सर्वे भवतः स्वभावं जानन्ति। महता परिश्रमेण मया भवदर्थं 10,000 रूप्यकाणि सञ्चितानि सन्ति। एतानि स्वीकृत्य भवान् नगरं गत्वा 10 धेनूः क्रीत्वा क्षीरवाणिज्येन जीवनं करोतु। धेनवः मानवाः इव न वञ्चयन्ति भवन्तम्। यदि भवान् अत्रैव वसेत् तर्हि एतद्ग्रामीणाः भवदीयं धनं वञ्चनया वशीकुर्युः इति उक्त्वा धनग्रन्थिं श्यामाय दत्तवती। दैवसंयोगात् तद्दिने रात्रौ एव सा परलोकं श्रितवती। श्यामः श्रद्धया पितामह्याः अन्त्यसंस्कारं कृतवान्। पितामह्या तथा उपदिष्टं तथैव करणीयं मया इति निश्चित्य सः नगरगमनसन्नाहम् आरब्धवान्। नगरं गत्वा आदौ प्रकोष्ठः कोऽपि अन्वेष्टव्यः खलु वासार्थम्। यावत् प्रकोष्ठः न प्राप्यते तावत् धनं कुत्र वा रक्षणीयम् इति प्रश्नः श्यामस्य पुरतः उपस्थितः। ग्रामप्रमुखाय न्यासरूपेण धनं समर्प्य नगरं गत्वा प्रकोष्ठम् अन्विष्य प्रत्यागत्य धनं नेष्यामि इति सः निर्णीतवान्। अतः धनग्रन्थिं स्वीकृत्य ग्रामप्रमुखस्य गृहं गतवान् सः। तत्समये ग्रामप्रमुखस्य तत्पत्न्याः च कलहः प्रवर्तमानः आसीत्। केषाञ्चिद्दिनानाम् अनन्तरम् आगमिष्यन्त्याः मातुः निमित्तम् उत्तमा एका शाटिका क्रेतव्या इति पत्न्याः इच्छा। किन्तु महाकृपणः ग्रामप्रमुखः एतत् निराकृतवान्। अतः तत्पत्नी नितरां क्रुद्धा। श्यामस्य आगमनं दृष्ट्वा सा कोपेन एव अन्तः गतवती। श्यामः धनग्रन्थिं ग्रामप्रमुखाय दत्त्वा दिनद्वयाभ्यन्तरे नगरतः प्रत्यागत्य धनं नेष्यामि, तावद्भवता एतत् सुरक्षिततया स्थापनीयम् इति प्रार्थितवान्। तदा ग्रामप्रमुखः अवश्यं रक्षयिष्यामि, परोपकारः मम धर्मः इति हसन् अवदत्। तस्मिन् एव काले पाकशालायां स्थितायाः क्रोधतप्तायाः ग्रामप्रमुखपत्न्याः हस्तात् जलघटः पतितः भग्नः च। ततः महान् शब्दः अपि उत्पन्नः। तं श्रुत्वा श्यामः अपृच्छत्, कः शब्दः सः इति। भूकम्पस्य आरम्भस्य सूचकः शब्दः सः। भवान् शीघ्रं निर्गच्छतु इतः इति अवदत् ग्रामप्रमुखः। श्यामस्य उपस्थितौ अपमानकरघटना कापि न प्रवर्तेत इति चिन्तयित्वा श्यामं शीघ्रं ततः प्रेषयितुं तथा उक्तवान् आसीत् सः। श्यामः नगरं गत्वा गृहप्राप्त्यर्थं बहुधा अन्वेषणं कृतवान्, किन्तु योग्यं भाटकगृहं न प्राप्तम्। निरन्तराटनात् सः नितरां श्रान्तः। महती पिपासा तम् अबाधत। अतः जलप्राप्त्यर्थं सः एकस्य गृहस्य द्वारं ताडितवान्। कः भवान्, किम् आवश्यकम् इति पृच्छन्ती काचित् षोडशी तरुणी द्वारम् उद्घाटितवती। किञ्चित् जलं लभ्येत, महती पिपासा मम इति अवदत् श्यामः। तात, कोऽपि आगतः अस्ति, पश्यतु इति उच्चैः उक्त्वा जलम् आनेतुम् अन्तः गतवती सा। पुत्र्याः आह्वानं श्रुत्वा बहिः आगतः बालमुकुन्दः अवदत्,
वराकी मम पुत्री भवन्तं दृष्ट्वा भीता सती माम् उच्चैः आहूतवती इति मन्ये। नूतनात् आगन्तुकात् बिभेति सा। किं करवाव विशाले तस्मिन् गृहे अहं मम पुत्री तरङ्गिणी च निवसावः। समीपे कस्यापि गृहम् अपि नास्ति। गृहस्य कञ्चन भागं भाटकाय दद्मः चेत् प्रतिवेशी लभ्यते इति चिन्तनं मम। किन्तु नगरसीमाप्रदेशे स्थितम् एतद् गृहं प्रति आगन्तुं कोऽपि न इच्छति इति। तावता तरङ्गिणी जलम् आनीय दत्तवती। श्यामः जलं पीत्वा नगरं प्रति स्वस्य आगमनस्य कारणं बालमुकुन्दं विस्तरेण निवेद्य अवदत्। यदि अत्र धेनुपालनं भवतः आक्षेपाय न स्यात् तर्हि योग्यं भाटकं दत्त्वा एतस्मिन् गृहे स्थातुम् अहं सिद्धः इति। एतत् श्रुतवतः बालमुकुन्दस्य मुखं विकसितम्। सः सन्तोषेण अवदत्, धेनवः पवित्राः मम गृहस्य पार्श्वे ताः सन्ति चेत् सौभाग्यं प्रवृद्धम् इव। कदा आगन्तुमिच्छति भवान्? भाटकं भवदिच्छानुगुणं भवतु इति। तदा तरङ्गिणी, तथा कथनं न युक्तं तात। व्यवहारे अस्पष्टता न भवेत्। भाटकं कियत् इति इदानीम् एव निश्चयः वरम् इति पितरम् उक्त्वा श्यामम् उद्दिश्य प्रतिमासं 200 रूप्यकाणि भाटकरूपेण दातव्यानि इति अवदत्। भाटकगृहस्य अप्राप्य नितरां निराशः आसीत् श्यामः। पानजलयाचनार्थं यत्र गतं तत्रैव भाटकगृहम् अपि प्राप्येत इति तस्य निरीक्षा सर्वथा न आसीत्। अतः सः तरङ्गिण्या सूचितस्य भाटकस्य दानम् अङ्गीकृत्य दिनद्वयाभ्यन्तरे वासार्थम् आगमिष्यामि इति उक्त्वा ततः निर्गतवान्। ग्रामं प्राप्य सः ग्रामप्रमुखस्य गृहं गत्वा आत्मना दत्तं धनं प्रतियाचितवान्। तत्समये ग्रामप्रमुखः मित्रैः सह जल्पनं कुर्वन् आसीत्। सः आश्चर्यं क्रोधं च प्रकटयन्, किं धनं? कदा दत्तं? किम् एतत् उच्यते भवता? इति अपृच्छत्। श्रीमन्, द्वित्रेभ्यः दिनेभ्यः पूर्वं यदा भूकम्पः आरब्धः आसीत् तदा मया धनग्रन्थिः भवते दत्तः खलु इति उक्तवान् श्यामः। एतत् श्रुत्वा उच्चैः हसन् भूस्वामी, आजन्मनः मया भूकम्पः एव न दृष्टः। मित्राणि, किं भवद्भिः वा कोऽपि भूकम्पः दृष्टः इति उक्तवान्। पार्श्वस्थाः सर्वे हसितवन्तः। पितामह्याः मरणस्य अनन्तरं भवतः मतिभ्रंशः जातः इति मन्ये। तदर्थम् एव 10,000 रूप्यकाणि स्वीकर्तुम् आगतः भवान्। रे मूर्ख, निर्गच्छतु इतः। इतः परं कुत्रापि एतादृशी अविवेकिता न दर्शनीया इति तिरस्कारभावेन उक्तवान् ग्रामप्रमुखः। ग्रामप्रमुखस्य मुखात् एतादृशं वचनं श्रुत्वा श्यामः दिग्भ्रान्तः। तस्य मुखं कान्तिहीनं जातम्। सः किंकर्तव्यतामूढः जातः। निराशः सन् सः नगरं गत्वा बालमुकुन्दं प्रवृत्तं समग्रं विस्तरेण निवेदितवान्। तत्समये तरङ्गिणी अपि पार्श्वे एव आसीत्। सर्वं श्रुत्वा बालमुकुन्दः अवदत्, मित्र, सर्वं ललाटलिखितम्। लब्धम् अपि कोऽपि वञ्चनया अपहृतवान् चेत् असहायाः वयं किं वा कर्तुं शक्नुयाम। अहो सर्वं विधिविलसितम् इति। तदा तरङ्गिणी उक्तवती, किमर्थम् एवम् उच्यते तात? ग्रामप्रमुखः वञ्चनया 10,000 रूप्यकाणि वशीकर्तुं न अर्हति। ततः धनं प्रतिप्राप्तुं प्रयासः करणीयः एव इति। तत् कथं शक्येत वत्से? श्यामेन न्यायरूपेण 10,000 रूप्यकाणि दत्तानि इत्यत्र नास्ति प्रमाणं किमपि। ग्रामप्रमुखः धनिकः अधिकारवान् च। तेन सह कलहः अपि क्लेशाय
इति निराशया उक्तवान् बालमुकुन्दः। अलं निराशया, धनस्य प्रतिप्राप्त्युपायम् अहं सूचयामि। तदनुगुणं भवद्भ्यां व्यवहृतं चेत् धनं निश्चयेन प्रतिप्राप्यते इति उक्त्वा तरङ्गिणी स्वयोजनां विवृतवती। ततः तौ एकां पेटिकां स्वीकृत्य नगरात् निर्गतवन्तौ। बालमुकुन्दः पेटिकया सह गत्वा ग्रामप्रमुखस्य गृहे आसन्दे उपविष्टवान्। श्यामः गृहात् बहिः मार्गे स्थितवान्। ग्रामप्रमुखः बालमुकुन्दं दृष्ट्वा पृच्छत्, महोदय, कः भवान्? किमर्थम् आगतं भवता? इति। बालमुकुन्दः अवदत्, महाशय, भवतः न्यायनिष्ठातां श्रुत्वा अहम् अत्र आगतः। एतस्यैव ग्रामस्य श्यामस्य भावी श्वशुरः अस्मि अहम् इति। श्यामनामश्रवणात् ग्रामप्रमुखः किञ्चिदिव भीतः सन् अपृच्छत्, मया किं वा साहाय्यं करणीयम् इति। तदा बालमुकुन्दः वदत्, अल्पं साहाय्यम् अपेक्ष्यते एव। एतस्मिन् ग्रामे राममन्दिरे एव श्यामस्य विवाहः प्रचलेत् इति तदीयपितामह्याः अपेक्षा आसीत्। विवाहव्ययार्थं मया 60,000 रूप्यकाणि आनीतानि। तानि न्यासरूपेण रक्षणीयानि भवता। आवश्यकतानुसारं वयं तदा तदा ततः किञ्चित् किञ्चित् स्वीकरिष्यामः। भवतः सद्व्यवहारः मया बहुधा श्रुतः। भवदधीनीकृतं धनं सुरक्षिततया स्थास्यति इति विचिन्त्य अत्र आगतं मया इति। किम् अधिककथनेन भवतः सेवां कर्तुं भगवता एव कल्पितः अवकाशः एषः इति विनयेन अवदत् ग्रामप्रमुखः। अत्रान्तरे श्यामः अन्तः आगत्य उक्तवान्, ह्यः आगतः अहं दिनद्वयात् पूर्वं न्यासरूपेण दत्तं धनं यदा प्रतियाचितवान् तदा पृष्टं भवता, कदा दत्तम् इति। यद्दिने मया धनं दत्तं तस्मिन् दिने भवतः पत्नी कुपिता आसीत्। पाकशालातः आगतं शब्दं श्रुत्वा अहं पृष्टवान्, कः शब्दः एषः इति। तदा भवता उक्तम् आसीत्, भूकम्पः आरब्धः इति। किं स्मृतं भवता इति। ग्रामप्रमुखः प्रीत्या श्यामस्य स्कन्धे हस्तं स्थापयित्वा, भवता न्यासरूपेण 10,000 रूप्यकाणि दत्तानि इति ह्यः अपि अहं स्मरामि स्म। तथापि विस्मृतम् इव अभिनयः कृतः। स च भवतः हिताय एव। मत्पार्श्वे ह्यः ये आसन् ते ऋणप्राप्त्यर्थम् आगताः आसन्। मया तेभ्यः ऋणदानं निराकृतम्। ते तु त्वरया धनम् अपेक्षन्ते स्म। यदि तेषां पुरतः धनं दद्याम् तर्हि उपायेन ते तत् वशीकुर्युः एव। भवान् लोकव्यवहारानभिज्ञः इत्यतः मया तथा कृतम्। येषोऽहं भवतः धनं प्रत्यर्पयामि इति उक्त्वा अन्तर्भागतः धनग्रन्थिम् आनीय श्यामाय दत्तवान्। श्यामः धनं स्वीकृत्य ततः निर्गतवान्। तदा बालमुकुन्दः स्यूतं गृहीत्वा उत्तिष्ठन्, भवतः कथनात् मया ज्ञातं यत् श्यामः व्यवहारे अचतुरः मन्दमतिश्च इति। एतादृशाय मया पुत्री सर्वथा नादीयते। उपकृतवते भवते अनेके धन्यवादाः इति उक्त्वा ततः निर्गतवान्। द्वारं प्रति आगतं धनं हस्तगतं न जातम् इति स्वगतं वदन् खेदेन आसन्दे उपविष्टवान् ग्रामप्रमुखः। अनन्तरदिने स्ववस्तुभिः साकं बालमुकुन्दस्य गृहं प्रति गतः श्यामः। भवतोः साहाय्येन एव मया नष्टप्रायं धनं प्रतिप्राप्तम्। वासार्थं गृहम् अपि प्राप्तम्। न जाने एतस्मात् ऋणात् मुक्तिः कथम् इति कृतज्ञतापूर्वकम् उक्तवान्। मम पुत्र्याः परिणयेन मम पुत्र्याः बुद्धिमत्ता भवतः श्रमशीलता च सम्मिलितः चेत् सुवर्णे सौगन्ध्यासंयोगः इव इति अवदत् बालमुकुन्दः।
ततः तरङ्गिणी श्यामयोः विवाहः शुभे मुहूर्ते सम्पन्नः। तौ सुखेन जीवितवन्तौ। कथा समाप्ता।